देवसवितां देवताभ्यो नमः नमः चक्षुषे नमो दिवे नमः पृथिव्यैः सम्प्रति सभां मे गोपायां महागणपतिदेवता सम्पूर्णः परिपूर्णता फलसिद्धिरस्तु। ब्रह्मणो वेदानेन तस्मै ब्रह्मज ब्रह्माय वायुर्कीर्तिप्रदां ददतु। देवनैनैनं प्रणयति देवदेवो उत्तरेत् ब्राह्मणेभ्यो दिनं दिनेभ्यो श्रीरङ्गास्पदं देवताभ्यो नमः। सपनि जया विजय समेत अपराजितायै नमो नमः। या देवी सर्वभूतेषु मृत्युरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। अपर्णायै नमो नमः। श्रीवैष्णव्यै नमो नमः। सौन्दर्यां देवताभ्यो नमः। కొంచెం ध्रुवन्ते राजा बृहस्पतिः ध्रुवन्त इन्द्रश्च शतमानं भवति सदा यः पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। सर ॐ ध्रुवन्ते राजा वरुणः ध्रुवन्देवो बृहस्पतिः ध्रुवन्त इन्द्रश्च राशिं च राष्ट्रं जयतां ध्रुवम्। शुभमुहूर्तोऽस्तु। शुभमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् आद्यन्तः आनुकूल्यता फलसिद्धिरस्तु। महालक्ष्मी कृपा कटाक्ष वीक्षणा परिपूर्णता फलसिद्धिरस्तु। ध्रुवेण हविषा तस्मै देवाभिब्रुवन् अयं च ब्रह्मणस्पतिः। ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्च अग्निश्च राष्ट्रं धारयतां ध्रुवम्।